ओके हरि ओम ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् मधुसूदनः। श्री भगवान हाँ जी, उवाच विषीदंतमिदं। कुतस्त्वा कौन सा विच विषीदंतमिदं वाक्यम्। विषीदंतमिदं वाक्यम् उवाच मधुसूदनः। समय बहनी यू कैन कंटिन्यू। श्री भगवान उवाच श्री भगवान, कुतस्त्वाकस्मलमिदं। श्री श्री भगवान उवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितं अनार्यजुष्ठम स्वर्ग्यम् अकीर्तिकरम् अर्जुन। क्लैब्यं मा स्मगमः पार्थ नैतत्त्वयुपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। क्लैब्यं क्लैब्यं मा स्मगमः पार्थ। पार्थ क्लैब्यं मा स्मगमः पार्थ नैतत्त्वयुपपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। कथं भीष्म मधुसूदन कथं भीष्ममहं संखे द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। इषुभिः प्रतियोत्स्यामि च मधुसूदन। द धू मतलब हैज टू बी स्ट्रेस्ड भगिनी। ओके द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरुनः त्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके। हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरः प्रदीग्धान्। हत्वार्थ अच्छा कामांस्तु द्वार्थ एतत् विच मैम कामांस्तु हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरः प्रदीग्धान्। रुधिर प्रदिग्धान। रुधि द धी हैज टू बी स्ट्रेस्ड। रुधिरः प्रदीग्धान्। हाँ बढ़िया। हम समय न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः। याने वहत्वान जिजीविषामः देवस्थिता प्रमुखे दार्थराष्ट्राः। भगिनी कैन यू से फ्रॉम नचाई तद्विद्म। न चैतद्विद्मः कतरन्नो गरीयः। द विसर्गम विल बी प्रोनाउंस्ड एज हाफ ह। नचैतद्विद्मः कतरन्नो गरीयः। न चैतद्विद्मः
कतरन्नो गरीयः यद्वा जयेम यदि वानो जयेयुः याने वहत्वाणजीविनः देवस्थिता प्रमुखे दार्थ धार्त राष्ट्राः ओके कार्पण्य दोषोपहत स्वभावः पृच्छामि त्वां धर्म सम्मूढचेताः यच्छ्रेयस्य निश्चितं ब्रूहि तन्मे शिष्यस्तेहं चाधि मां त्वां प्रपन्नम् कार्पण्य दोषोपहत स्वभावः पृच्छामि त्वां धर्म सम्मूढचेताः यच्छ्रेयस्य निश्चित धर्म सम्मूढचेताः धर्म सम्मूढचेताः अच्छा ओके धर्म सम्मूढचेताः यच्छ्रेयस्य निश्चितं ब्रूहि तन्मे शिष्यस्तेहं शाधि मां त्वां प्रपन्नम् ओके मैम शिष्यस्तेहं शाधि मां त्वां प्रपन्नम् नहि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् विच मैम नहि प्रपश्यामि ममापनुद्यात् एतत् श्लोकं नहि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छो बिट्वीन् हि अण्ड् प्रपश्यामि सो इट् विल् बि नहि प्रपश्यामि देयर् विल् बि अ इप् साउंड बिट्वीन् दोस् टु वर्ड्स् ओके नहि प्रपश्यामि ठीक है आम् सम्यक् नहि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् ठीक है संजय उवाच एवमुक्त्वा ऋषिकेशम् भूराकेशः परन्तप नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोचानन्वशोचस्त्वं प्रज्ञावादांश भाषशे गतासूणगतासूंश्च नानुशोचन्ति पण्डिताः नत्वेवाहं श्री भगवान उवाच भगिनी इट इज श्री इट इज श्री श्री आम भगिनी हाँ श्री भगवान उवाच अशोचानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासे गुणगतास् भाषसे आम भगिनी गतासूणगतासूंश्च नानुशोचन्ति पण्डिताः
नत्वे वाहं जातु नासं नत्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहांतरः प्राप्तिः धीरस्तत्रण मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्याः तां तितिक्षस्व भारत यं हि नौ व्यथयन्तेथे यं हि नौ व्यथयन्तेते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोम्रतत्वाय कल्पते नासतो विद्यते भा समदुःखसुखं धीरं सोम्रतत्वाय कल्पते सोम्रतत्वाय नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोन्तः स्त्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देह विच मैम विनाशमव्ययस्य न कश्चित् कर्तुमर्हति अर्हति न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यशोक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति शरीरिणः नित्यशोक्ता शरीरिणः नित्यस्योक्ता शरीरिणः नित्यस्योक्ता शरीरिणः नित्यस्योक्ता शरीरिणः नित्यश देयर इज नो श इट इज स नित्यस्योक्ता नित्यस्योक्ता समी भगिनी नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भवितावान् भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययम् कथं सपुरुषं पार्थ कं घातयति हन्तिकम् कथं सपुरुषः पार्थ
कम घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नवानि गृह्णाति नरोपराणि गृह्णाति ओके नवानि गृह्णाति नरोपराणि ओके भगिनी आम ओके तथा शरीराणि विहाय जीर्णानि अन्यानि सम्याति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योयमदाह्योयम् अक्लेद्यो शोष एव च नित्यः सर्वगतस्थानुः अचलोयं सनातनः अव्यक्त बहु उत्तमं भगिनि विल् डू द रेस्ट् आफ् द श्लोकास् इन् द नेक्स्ट् प्राक्टिस् सेशन् ओके ओके मेम् ओके मेम् धन्यवादः